ॐ श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तप्रकरणं पठन्तः स्मः। तिङन्ते अपि तत्र दिवादिप्रकरणम् अस्माभिः गतपाठे उपसंहृतं। दिवादिप्रकरणस्य अस्माकं क्रमे अन्तिमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अन्तिमे पाठे वयं तत्र क्लिदु आर्द्रीभावे निमिदा स्नेहने निक्षिदा स्नेहमोचनयोः ऋधुवृद्धौ वृधु अभिकाङ्क्षायाम् इति एतान् धातून् पठितवन्तः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। इह पुषादौ पाठात् तु अमिदत् इति सिद्धमित्याशङ्क्य इष्टापत्या परिहरति द्युतादिभ्यो बहिरेव आत्मनेपदिषु पाठस्तूचितः इति। सूचित इति पाठे तु सुतराम् उचितः इति व्याख्येयम्। क्षिदेत्यादि व्यक्तम् इति अयं च व्याख्यायाः भागः पठितः। एतद् व्याख्याभागपुरस्सरं गणः अयं तत्र अस्माभिः सम्पन्नतां नीतः अयं गणः। तत्र अयम् एकादशः अन्तिमः पाठः दिवादिप्रकरणस्य आसीत्। अधुना तावत् अग्रिमस्य प्रकरणस्य आरम्भः भवति। तत्र एतावता वयं चतुरः गणान् पठितवन्तः। प्रथमस्तत्र भ्वादिगणः, द्वितीयस्तत्र अदादिगणः, तृतीयस्तत्र जुहोत्यादिगणः, चतुर्थस्तत्र दिवादिगणः। अधुना तावत् पञ्चमः गणः अस्माकं क्रमे तत्र आरब्धो भवति। सोऽयं गणः श्नुविकरणः स्वादिगणः भवति। तत्र मूले ग्रन्थे उच्यते अथ तिङन्ते स्वादिप्रकरणं, तिङन्तभागे स्वादिप्रकरणम् उच्यते इति, पठ्यते वा। व्याख्याता कथयति अथ श्नुविकरणात् धातवो निरूप्यन्ते। श्नुविकरणाः सन्ति ये धातवः, तेषां निरूपणम् अधुना वयं कुर्मः। तत्र कथयति श्नुयधातुः शोपदेशः, मूले श्नुय अभिषवे इत्युक्तम्। अयं च शोपदेशः धातुः वर्तते। अनिट्, व्याख्याता कथयति अनिट् कथयति इतः आरभ्य ञित्वात् उभयपदिनः। नाम इतः आरभ्य अग्रे धातवः पठ्यन्ते, ते ञितः वर्तन्ते। क्व यावत् सन्ति इति द्रष्टव्यं। प्रायः अग्रे सर्वेपि धातवः तु ञितः न सन्ति, परन्तु धुञ्-कम्पने इति कश्चन धातुः अग्रे पठिष्यते। 55-12-शततमः धातुः। तद्धातुं यावत् तत्र ञितः उभयपदिनः पठ्यन्ते। ततः अग्रे टुदु उपतापे इति पठिष्यते, परस्मैपदिनः केचन धातवः। ततः अग्रे आरब्धः भविष्यन्ति। भवतु नाम
सुरासन्धानमिति मूले आदौ पङ्क्तिः पठनीया। अभिशवः स्रपनं पीडनं स्नानं सुरासन्धानं च इति एतावन्तः अर्थाः वर्तन्ते। स्रपनमिति न स्नपनम् इति। अभिशवः स्नपनं नाम तत्र षणाधातोः ण्यन्तात् ल्युडन्तः प्रयोगः अयं। कः? स्नपनं खलु, नाम स्नानं करोति, स्नानं कारयति। स्नानस्य कारणं न तु स्नानकरणम्, अपि तु स्नानकारणं स्नपनम् इति भवति। पीडनं नाम यथा वस्त्रस्य निष्पीडनं वयं कुर्मः खलु, तादृशे अर्थे। किञ्च स्नानम् इत्यपि अर्थः वर्तते। सुरासन्धानं च इति नाम इति अभिशवशब्दस्य अर्थाः भवन्ति। कथयति? सुरोत्पादनमित्यर्थः। सुरा नाम मदिरा, तस्य उत्पादनं, मदिरायाः उत्पादनस्यापि कश्चन क्रमः, कश्चन प्रकारः इति मूले उच्यते। तत्र स्नाने अकर्मकः। स्नानार्थे तु धातुरयम् अकर्मको भवति इत्युच्यते इति धातोः अर्थविषये चर्चां कृत्वा ततः अग्रे एतद्गणीयां विकरणव्यवस्थां कथयन्नस्ति ग्रन्थकारः। तदर्थं सूत्रं पठ्यते। स्वादिभ्यश्नुः इति इत्यस्ति। तत्र स्वादिभ्यः सु आदिः येषां ते स्वादयः। सु नाम अयमेव धातुः, शोपदेशः अयं धातुः भवति। धात्वादेः शः सः इत्यनेन अस्य षकारस्य सत्वं भवति, सु इति लभ्यते। ञ इत्यस्य तु इति संज्ञा भवत्येव। अतः स्वादिः अयं गणः भवति। अतः एभ्यः स्वादिभ्यः बहुव्रीहि समासः भवति। पञ्चमी विभक्तेः बहुवचनान्तञ्च इदं क्रियापदं भवति। श्नुः इत्युच्यते। श्नुः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। सम्यक्। आम्, कर्तरि शपु एतस्मात् सूत्रात् कर्तरि इत्यनुवर्तते। सार्वधातुके यक् एतस्माच्च सूत्रात् सार्वधातुके इत्यनुवर्तते। तत्र सूत्रार्थः सरलः एव इति कृत्वा मूले तु किमपि नोक्तं। व्याख्याता पाठकसौकर्याय तत्र सूत्रार्थं कथयन्नस्ति। कथयति? कर्तृर्थे सार्वधातुके, परसप्तमी भवति सा, परे इति तत्र अध्याहार्यं। कर्तृर्थे सार्वधातुके स्वादिभ्यः श्नुः स्यात् इति अर्थः। शपोपवादः। शप् सामान्येन विहितः भवति, अयं विशेषतया विहितः इति कृत्वा शपः अपवादः एषः श्नुः भवति इति। सम्यक्। सुनोतीति इत्युच्यते। लटलकारे प्रथमपुरुषस्य एकवचनम् इदं भवति। सु इति धातुः तिप् प्रत्ययः भवति, तदेव व्याख्याता कथयति। लटस्तिपि श्नुः न शपं प्रबाध्ये श्नुः भवति। श्नुः षित् वर्तते, तदेव कथयति। शकारः इत् षित्वेन सार्वधातुकत्वात् सार्वधातुकमपि इति ङित्वात् तस्मिन् परे धातोर्नगुणः। एतां पङ्क्तिं यदि दिवादिगणस्य आरम्भे अपि लिखति दिवधातुसन्दर्भे अथवा तत्र गुणशङ्कायां जातायां, तर्हि पाठकानां सौकर्यं भवति। अस्तु, यद्यपि दीव्यचित्यादिषु तु हरिच इति दीर्घः पठितः,
परन्तु मध्ये क्वचित् यत्र हलिच इत्यस्य प्रवृत्तिः नासीत् तत्रापि गुणनिषेधः सार्वधातुकमिति अतिदेशकारणात् ङिति च इत्यस्य सूत्रस्य प्रवृत्त्या अस्माभिः पठितः, तदपि न विस्मर्तव्यम्। अस्तु, भवतु। तर्हि कथयति श्नोस्तु तिपमाश्रित्य गुणः इति भावः। श्नोः तु भवति, धातोः न भवति न। सु इति धातोः गुणः न भवति, यतोहि श्नुः ङित् वर्तते। परन्तु श्नु इत्येतस्य तु गुणः भवति, कुतः? तिपमाश्रित्य। तिप् यः वर्तते सः ङित् नास्ति, सार्वधातुकम् अपित्। अपित् सार्वधातुकं ङित्वत् स्यात्, तिप् तु पित् अस्ति। अतः अपितः ये भविष्यन्ति द्विवचने बहुवचने च प्रथममध्यम उत्तमेषु पुरुषेषु, तेषु परतः तु अस्य श्नोः अपि गुणः न भविष्यति। सम्यक्। अतः तिपि सिपिमिपि तु गुणः भविष्यति। अतः सुनोति इति प्रथमपुरुषस्य एकवचने रूपं भवति। सुनुतः द्विवचने मूले उक्तं खलु, कथयति तसः ङित्वात् श्नोर्नगुण इति भावः। बहुवचने कथयति सुनु अन्ति इति स्थिते अचिष्णुधातुभ्रुवाङ्योर्यम् इति ऊनम् आशङ्क्याः हुष्णुवोरिति। हुष्णुवोः सार्वधातुके एवं खलु इति सूत्रं पूर्वं पठितमस्ति। कथयति इति यण, एतेन यण भवति। सुनु अन्ति, सुन् व अन्ति, सुन्वन्ति इति रूपं भवति। सम्यक्। इति प्रथमपुरुषः। मध्यमपुरुषस्य रूपाणि कथयति व्याख्याता। सुनोषि षत्वं भविष्यति, सिपः यतोहि इणः परकत्वं, सकारावयवभूतः अयं प्रत्ययावयवभूतः अयं षकारः लभ्यते। अतः सम्यक्। सुनोषि सुनुथः सुनुथा इति मध्यमपुरुषः। उत्तमपुरुषस्य एकवचनस्य रूपं कथयति सुनोमि। अग्रे कथयति वसिमसि च लोपश्चास्यान्यदरस्यामोः इति उकारलोपविकल्पं मत्वा आहा सुन्वः सुनुमः। एवं खलु प्रायः शु धातु पठनवेलायाम् इदं सूत्रमस्माभिः पूर्वं पठितमस्ति। एतेन उकारलोपविकल्पः भवति मोः परयोः। अतः सुन्वः सुनुवः इत्यपि भवति, बहुवचने सुन्मः सुनुमः इत्यपि रूपद्वयं भवति इति। समीचीनम्। इति लट्लकारः। अग्रे कथयति अथ लटस्तङि सुनुते सुन्वाते सुन्वते एवं, यतोहि ङित् अस्ति, ङित्वात् उभयपदित्वं भवति, तस्मात् परस्मैपदपक्षे अपि रूपाणि भवन्ति, आत्मनेपदपक्षे तु रूपाणि भवन्त्येव। कथयति अथ लटस्तङि सुनुते सुन्वाते सुन्वते सुनुषे सुन्वाते सुनुध्वे सुन्वे इति सिद्धवत्कृत्याः सुन्वहे सुनुवहे मूले सुन्वहे सुनुवहे। कथयति लोपश्चास्यान्यदरस्यामोः इति उकारलोपविकल्पिति भावः सुन्महे सुनुमहे इत्यपि ज्ञेयम् इति व्याख्याता पूरयति लकारम्। तत्र लिटि परस्मैपदपक्षस्य रूपम् एकं मूले कथयति सुषाव। अन्यानि रूपाणि व्याख्याता कथयन् अस्ति। सुषाव सुषुवतुः सुषुवुः। मध्यमपुरुषे कथयति सुषुविथः सुषोथ विकल्पेन इट्। सुषुवथुः सुषुव इति मध्यमपुरुषः। सुषाव सुषुव नलुत्तमो वा। सुषुविव सुषुविम इति च उत्तमपुरुषः भवति। अथ लिटस्तङ्याः सुषुवे। अन्यानि रूपाणि व्याख्याता कथयति सुषुवे इति एतदनन्तरं कथयति सुषुवाते सुषुविरे सुषुविषे सुषुवाथे सुषुविध्वे सुषुवे सुषुविवहे सुषुविमहे। सम्यक्।
ततः अग्रे लुटः प्रयोगः उच्यते सोता। कथयति अनिट्त्वसूचनमिदं किं नाम अयं धातुः अनिट् वर्तते। डिटि तु विशेषव्यवस्था भवति, परन्तु लुटि तावत् न, वस्तुतः धातुः अयम् अनिडेव। तर्हि परस्मैपदपक्षे सोता सोतारौ सोतारः, सोतासि सोतास्थः सोतास्थ, सोतास्मि सोतास्वः सोतास्मः। लुटि सोता सोतारौ सोतारः, सोतासे सोतासाथे सोताद्वे, सोताहे सोतास्वहे सोतास्महे। सम्यक्। लृटः रूपं मूले न दत्तं, परन्तु व्याख्यात्र उच्यमानमस्ति। सोष्यते सोष्यति सोष्येते। तर्हि परस्मैपदपक्षे सोष्यति सोष्यतः सोष्यन्ति, सोष्यसि सोष्यथः सोष्यथः, सोष्यामि सोष्यावः सोष्यामः। आत्मनेपदपक्षे सोष्यते सोष्येते सोष्यन्ते, सोष्यसि सोष्येते सोष्यध्वे, सोष्ये सोष्यावहे सोष्यामहे। ततः लोटि व्याख्याता कथयति सुनोतु सुनुतात् सुनुतां सुन्वन्तु इति सिद्धवत्कृत्याः सुनु मध्यमपुरुषस्य एकवचनस्य रूपं भवति। कथयति अत्र पठितां व्यवस्थां स्मारयति। उतश्च प्रत्ययादसंयोगपूर्वात् इति हेर् लुक्। अतः सुनु सुनुतात् सुनुतं सुनुत सुनवानि। कथयति उष्णोः सार्वधातुः इति यणं बाधित्वा परत्वात् गुणः, आटः पित्वेन अङित्वादिति भावः। अतः उत्तमपुरुषस्य एकवचने सुनवानि। कथयति सुनवाव सुनवाम। अग्रे कथयति लोटस्तङि सुनुतां सुन्वातां सुन्वतां सुनुष्व सुन्वातां सुनुध्वम् इति सिद्धवत्कृत्याः सुनवै इति अस्ति। नाम उत्तमपुरुषस्य एकवचनस्य रूपम् उदे प्रदत्तम्। कथयति इति कथयति उष्णुवोः इति यणं बाधित्वा परत्वात् गुणः, आटः पित्वेन ङित्वा भावादिति भावः। सुनवावहै सुनवामहै इति। अग्रे कथयति तत्र लङः परस्मैपदपक्षे कथयति असुनोत् असुनुताम् असुन्वन्, असुनोः असुनवम् असुनुव। तत्र असुनोत् असुन्वम् असुन्वन् इति प्रथमपुरुषः। तर्हि मध्यमपुरुषे कथं रूपाणि? असुनोः असुनुतम् असुनुत इत्यपि वक्तव्यं। तद् व्याख्यात्रा नोक्तमस्ति, अवधानं कुर्वन्तु। आम्, ततः उत्तमपुरुषे असुनुवम् असुनवं मध्यमपुरुषे रूपद्वयम् असुनुव असुन्व विकल्पेन लोपे सति। असुनुता खलु, तत्र असुनुता इति तु आत्मनेपदपक्षे अस्ति, परन्तु परस्मैपदे पक्षे एव रूपाणि अस्माभिः सर्वाणि नोक्तानि खलु। नाम बहुवचनस्य रूपम् अवशिष्टं। किम्? असुनुव असुन्म असुनुम असुन्म इत्येवं रीत्या। अग्रे कथयति असुनत असुन्वाताम् असुन्वत इत्याद्युह्यम्। प्रथमपुरुषस्य एव अस्ति, मध्यमपुरुषे अपि वक्तव्यानि। असुनुथाः असुन्वाथाम् असुनुध्वम्, असुन्वि असुनुवहि असुन्वहि, एवं खलु। उतश्च प्रत्ययादसंयोगपूर्वात् नैव एतन्न तदेव।
लोपश्चास्यान्यदृश्यामोः इति। तर्हि द्विवचने कथम्? असुनुवहि असुन्वहि, बहुवचने असुनुमहि असुन्महि इति इमानि रूपाणि भविष्यन्ति। सम्यक्। ततः कर्तरि विधिलिङ्लकारः इति अग्रे कथयति। सुनुयादिति मूले एकं रूपं प्रदत्तमस्ति खलु, सुनुयात्। सुनुयात्, सुनुयातां, सुनुयुः, सुनुयाः, सुनुयातं, सुनुयात, सुनुयां, सुनुयाव, सुनुयाम। इदानीं कथयति, व्याख्याता कथयति, यासुटो ङित्वात् श्नोर्नुगुण इति भावः। अस्तु, सुयादिति आशीर्लिङ्गकारः। परन्तु आत्मनेपदपक्षे एव मूले दत्तं खलु सुनुयात् इति। तर्हि परस्मैपदपक्षे कथं रूपं? तदपि खलु वक्तव्यं। तद्व्याख्यात्रा अपि नोक्तं, मूले अपि नास्ति। तर्हि कथं रूपाणि? सुन्वीत, सुन्वीयातां, सुन्वीनं, सुन्वीथाः, सुन्वीयाथां, सुन्वीध्वं, सुन्वीय, सुन्वीवहि, सुन्वीमहि। इदानीम् आशीर्लिङ्गं गृह्णीमः। तत्र परस्मैपदपक्षे रूपं सूयात् इति मूले प्रदत्तं वर्तते। व्याख्याता कथयति, आशीर्लिङ्गे अकृसार्धातुकयोर्दीर्घ इति दीर्घ इति भावः। सम्यक्। तर्हि सूयात्, सूयास्तां, सूयासुः, सूयाः, सूयास्तं, सूयास्ता, सूयासं, सूयास्व, सूयास्म। ततः आशीर्लिङ्गे आत्मनेपदे सोशीष्ट, सोशीष्ट, सोषीयास्तां, सोषीरन्, सोषीष्ठाः, सोषीयास्थां, सोषीढ्वं, सोषीय, सोषीवहि, सोषीमहि इति इमानि रूपाणि भवन्ति। सम्यक्। इदानीम् अग्रे लकारः अस्ति लुङ्लकारः। कथयति, लुङि परस्मैपदे सिचः इण् निषेधे प्राप्ते आह। तत्र कश्चन विशेषः अस्ति। किम्? आम्, स्तूसु धुञ्भ्य इति मूले उक्तं खलु। स्तूसु धुञ्भ्य इति इट् कथमस्ति सूत्रं समग्रं? स्तूसु धुञ्भ्यः परस्मैपदेषु इति ईट् कथयति। इति ईड् इति कथयति, असाविष्टामिति। मूले किं रूपं दत्तम्? असावीत्। अन्यानि रूपाणि कथम्? असावीत्, असाविष्टाम्। आत्मनेपदपक्षे तु असोष्ट इति दत्तमस्ति खलु। अस्तु, तर्हि असावीत्, असाविष्टाम्, असाविषुः खलु। असावीः, असाविष्टम्, असाविष्टा, असाविषम्, असाविश्व, असाविष्म इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे असोष्टा मूले दत्तमस्ति खलु एकं रूपं। व्याख्याता कथयति, असोषाताम् इत्यादि। कथं रूपाणि? असोष्ट, असोषाताम्, असोषत, असोष्ठाः, असोषाथाम्, असोढ्वम्, असोषि, असोष्वहि, असोष्महि इति एवं रूपाणि भवन्ति। सम्यक्। ततः लृङ्लकारे परस्मैपदपक्षे असोष्यत् इति मूले उक्तं। रूपाणि वदामः। असोष्यत्, असोष्यताम्, असोष्यन्, असोष्यः, असोष्यतम्, असोष्यत, असोष्यम्, असोष्याव, असोष्याम। आत्मनेपदपक्षे असोष्यत, असोष्येताम्, असोष्यन्त, असोष्यथाः, असोष्येथाम्, असोष्यध्वम्, असोष्ये, असोष्यावहि, असोष्यामहि इति इमानि रूपाणि भवन्ति। व्याख्याता कथयति, उपसर्गात् सुनोति सुवति इति षत्वं मत्वा आह अभिशृणोति, अभ्यशृणोत्, अभिसुषाव खलु, असुनोत्, असुनोत् इति तत्र
लङ्लकारे साधितं खलु। अतः तत्र असुनोत् इत्यत्र अभिति उपसर्गः यदि भवति तर्हि तदेव उपसर्गात् सुनोत् सुवित् इत्यनेन षत्वं भवति। तर्हि अभ्यशृणोत् इति वस्तुतः व्याख्याता किं कथयति, अभिशृणोतीति, तथा नास्ति खलु, अभ्यशृणोत् इत्यस्ति। मूले तु अभ्यशृणोत् इति दृश्यते, लङः प्रयोगः दृश्यते अभि इति उपसर्गपूर्वकतया। ततः अभिसुषाव, व्याख्याता किमपि भिन्नमेव कथयति, अभ्यशृणोत्। सत्यं सत्यं सत्यं, मम एव प्रमादः क्षन्तव्यः। मूले अभिशृणोति इति आदौ अस्ति, सत्यं। तत्र तु उपसर्गात् शृणोति सिद्ध्यति, तदेव अहं कथयामि अड्व्यवाये कथमिति। अस्तु, कथयति शात्परत्वात् णत्वम्। अग्रे कथयति अभ्युष्णोत्, कथयति प्राक्सितादड्व्यवायेऽपि इति षत्वं पूर्वं पठितमस्ति। ततः मूले किमुक्तम्, अभिसुषाव, अभिशृणोत् इति लटः अस्ति मूले, अभ्युष्णोत् इति लङः अस्ति, अभिसुषाव इति लिटः अस्ति, एवं खलु। कथयति स्थादिष्वभ्यासेन चाभ्यासस्य इति नियमात् अभ्यासस्य नशः इति। अतः अभिसुषाव इत्येव भवति। आदेशप्रत्ययोः इति उत्तरखण्डस्य शः इत्युक्तम् इति अत्रत्यः कश्चन विशेषः। अग्रे पुनः किमपि उच्यते, षत्वविधायकं सूत्रमेव उच्यमानमस्ति। तच्च एवं सुनोदेस्य सनोः इति। सुनोदेः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। स्यसनोः, स्यश्च सञ्च, स्यसनं तयोः, स्यसनोः, एवं खलु। सप्तमी विभक्तेः द्विवचनान्तता भवति, अत्र परसप्तमी भवति। कथयति अपदान्तस्य मूर्धन्यः इति अधिकृतम्। सम्यक्। नरपर इत्यतः न इत्यनुवर्तते, तदा शो न स्यादिति सूत्रार्थः द्रष्टव्यः। स्ये सनि च, नाम स्य यदा परतः भवति तदा, अपि च सन् यदा परतः भवति तदा। सुयः शो न स्यात्, सुय इति धातोः यः सकारः तस्य षत्वं न भवति। स्ये उदाहरति, विशोष्यति इति मूले, विशोष्यति इति, शोष्यति इति प्रयोगः साधितः खलु लृटि। तत्र स्ये परतः वर्तते, उपसर्गात् परतः विद्यमानस्य धातोः अत्र सत्सु निमित्तेष्वपि षत्वं न भवति इति भावः। तदेव कथयन्नस्ति व्याख्याता, अत्र उपसर्गात् सुनोति इति प्राप्तः शो न भवति, सनि तु अभिसुसूः इत्युदाहरणं। तस्य सिद्धिं च कथयति, किं, श्रुयः सनि द्वित्वे अभिसुसूस इति सन्नन्तात् क्विपि अतो लोपे अभिसुसूस इत्यस्मात् हल्यादिलोपे सस्य ऋत्वे रोरुधाय दीर्घ दीर्घे रेफस्य विसर्गः, खलु। इति अभिसुसूः इति सन्नन्ते, नाम तत्र तदेव सनि परतः षत्वनिषेधस्य इदम् उदाहरणम् उक्तं। तर्हि सुसूषति इति तु नोदाहरणं, कुतः, स्तौत्रिण्योरेव शून्यभ्यासात् इति नियमादेव षत्वाभावसिद्धेः इत्यलम् इति विशेषः कश्चन उक्तः। यद्यपि मूले सनि परतः उदाहरणं न उक्तमस्ति, सन् प्रकरणे कदाचित् चर्च्येत। सम्यक्। परन्तु अत्र तु व्याख्यात्रा तु पाठकसौकर्यार्थं सन्पर्कत्वे अपि षत्वनिषेधस्य उदाहरणं प्रस्तुतम्।
समीचीनं। ततः श्रीबन्धन इति अग्रिमः धातुः भवति। अयमपि शोपदेशः वेट् च, तदेव कथयति शोपदेशः अनिट् च, क्षन्तव्यः वेट् वेट् इति न, उभयपदी इति मया वक्तव्यमासीत्। शोपदेशः उभयपदी च, परन्तु अनिट् अपि अस्ति, अतः व्याख्याता कथयति शोपदेशः अनिट् च, कथयति शून्य इव रूपाणि इति। सिनोति व्याख्या ततः मूले उक्तं विसिनोति, कथयति विसिनोति सात्पदाद्यो इति षत्वनिषेधः। उपसर्गात् सुनोति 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 सुपति इति तु नशः, सुनोत्यादिषु अनन्तरभावादिति भावः। सिषायेति नमि वृद्धौ आयादेशः, अतुसादौ एरनेकाचौ संयोगपूर्वस्य इति यण शिष्यतुः इत्यादि लिटस्तन्याः शिष्ये इति। शिशि ए इति स्थिते एरनेकाचः इति यणिति भावः, शिष्यात् शिष्यरित्यादि असैषीत् इति। एते केचन विशिष्टाः व्याख्यात्रापि चर्चिताः, ये मूले उक्ताः वर्तन्ते। अन्यानि रूपाणि तु वयं क्रमशः अस्य वदामः धातोः। तत्र लिटि परस्मैपदे सुनोति सिनुतः सिन्वन्ति, सिनोषि सिनुतः सिनुधः, सिनोमि सिनुवः सिन्वः सिनुमः सिन्मः इति उत्तमपुरुषरूपाणि। ततः लटि सिनुते सिन्वाते सिन्वते, सिनुषे सिन्वाथे सिनुध्वे, सिन्वे सिनुवहे सिन्वहे सिनुमहे सिन्महे। लिटि परस्मैपदे सिषाय शिष्यतुः शिष्युः, एवं खलु। मध्यमपुरुषे सिषेथ सिषयिथ शिष्यतुः शिष्य, शिषय शिषाय शिष्यव शिष्यम। आत्मनेपदपक्षे शिष्ये, एवं खलु। शिष्याते शिशिरे शिशिषे, शिष्याथे शिष्यध्वे, शिष्ये शिशिवहे शिशिमहे। ततः लुटि नैव सत्यं, लुटः परस्मैपदपक्षे सेता सेतारौ सेतारः, अयं तदेव बन्धनार्थकः धातुः इत्यपि अस्माभिः स्मर्तव्यः। मध्यमपुरुषे सेतासि सेतास्थः सेतास्थः, सेतास्मि सेतास्वः सेतास्मः। लुटि आत्मनेपदपक्षे सेता सेतारौ सेतारः, सेतासे सेतासाथे सेताध्वे, सेताहे सेतास्वहे सेतास्महे। सम्यक्। ततः लृटि परस्मैपदे शेष्यति शेष्यतः शेष्यन्ति, शेष्यसि शेष्यतः शेष्यतः, शेष्यामि शेष्यावः शेष्यामः। आत्मनेपदपक्षे शेष्यते शेष्येते शेष्यन्ते, शेष्यसे शेष्येथे शेष्यध्वे, शेष्ये शेष्यावहे शेष्यामहे। ततः लोटि परस्मैपदे सिनोतु सिनुतात् सिनुतां सिन्वन्तु, सिनु सिनुतात् सिनुतं सिनुता, सिनवानि सिनवाव सिनवाम। आत्मनेपदपक्षे सिनुतां सिन्वातां सिन्वतां, सिनुष्व सिन्वातां सिनुध्वं, सिनवै सिनवावहै सिनवामहै। सम्यक्। अग्रे लङ्लकारः भवति, तस्य परस्मैपदपक्षे असिनोत् असिनुताम् असिन्वन्, असिनोः असिनुतम् असिनुत, असिनवम् असिनुव असिन्व असिनुव असिन्म। तत्र विकल्पेन
लोपश्चास्यान्नत्र स्यामोह इति तत्र तत्र सत्सु निमित्तेषु स्मर्तव्यम्। लङि आत्मनेपदपक्षे असिनुता असिन्वाताम् असिन्वता असिनुथाः असिन्वाथाम् असिनुध्वम् असिन्वि असिनुवहि असिन्वहि असिनुमहि असिन्महि इति इमानि रूपाणि भवन्ति। ततः विधिलिङि परस्मैपदे तत्र परस्मैपदे विधिलिङि सिनुयात् सिनुयातां सिनुयुः सिनुयाः सिनुयातं सिनुयात सिनुयां सिनुयाव सिनुयाम। विधिलिङि सिन्वीत् सिन्वीयातां सिन्वीरन् सिन्वीथाः सिन्वीयाथां सिन्वीध्वं सिन्वीय सिन्वीवहि सिन्वीमहि। खलु आशिलिङि परस्मैपदपक्षे सीयात् सीयास्तां सीयासुः सीयाः सीयास्तं सीयास्त सीयासं सीयास्व सीयास्म। आत्मनेपदपक्षे शेषीष्ट शेषीयास्तां शेषीरन् शेषीष्ठाः शेषीयास्थां शेषीध्वं शेषीय शेषीवहि शेषीमहि। लुङि परस्मैपदपक्षे असैषीत् असैष्टाम् असैषुः असैषीः असैष्टम् असैष्ट असैषम् असैष्व असैष्म। लुङि परस्मैपद आम् तत्र आत्मनेपदपक्षे परस्मैपदपक्षीयाणि तु उक्तानि रूपाणि अशेष्ट अशेषाताम् अशेषत अशेष्ठाः अशेषाथाम् अशेध्वम् अशेषि अशेष्वहि अशेष्महि। लृङि परस्मैपदे अशेष्यत् अशेष्यताम् अशेष्यन् अशेष्यः अशेष्यतम् अशेष्यत अशेष्यम् अशेष्याव अशेष्याम। आत्मनेपदपक्षे अशेष्यत अशेष्येताम् अशेष्यन्त अशेष्यथाः अशेष्येथाम् अशेष्यध्वम्। सम्यक्। अशेष्ये अशेष्यावहि अशेष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे किमस्ति उच्यमानम् इति पश्यामः। बन्धने इति अस्य धातोः इमानि रूपाणि अस्माभिः पठितानि। अधुना अग्रे अस्ति ष्ञ निशाने कथयति तारव्यादिः एकं रूपं मूलदत्तं श्वेता तावदेव नाम अनिडस्ति अयमपि इति ज्ञापनाय। व्याख्याता किमपि कथयन् अस्ति वा पश्यामः। कथयति निशान इति ष्ञवत् नाम ष्ञवत् रूपाणि भवन्ति अस्यापि। तर्हि वदामः रूपाणि। लिटि आम् तत्र शिनोति एवं खलु शिनोति शिनुतः शिन्वन्ति शिनोषि शिनुतः शिनुथ शिनोमि शिनुवः शिन्वः शिनुमः शिन्मः एवं किल। आत्मनेपदपक्षे शिनुते शिन्वाते शिन्वते शिनुषे शिन्वाथे शिनुध्वे शिन्वे शिनुवहे शिन्वहे शिन्महे शिनुमहे शिनुमहे शिन्महे। ततः लिटि परस्मैपदे शिशाय शिष्यतुः शिष्युः एवं खलु। शिशेथ शिशयिथ शिष्यथुः शिष्य शिशाय शिशय शिशिव शिशिम। आत्मनेपदपक्षे शिष्ये शिष्याते शिशिरे शिशिषे शिष्याथे शिशिध्वे शिष्ये शिष्ये शिशिवहे शिशिमहे। ततः लोटि मूले एकमेव रूपं दत्तमस्ति खलु श्वेता श्वेता श्वेतारौ श्वेतारः श्वेतासि श्वेतास्थः श्वेतास्थ श्वेतास्मि श्वेतास्वः श्वेतास्मः। आत्मनेपदपक्षे श्वेता श्वेतारौ श्वेतारः श्वेतासे श्वेतासाथे श्वेताध्ये श्वेताहे श्वेतास्वहे श्वेतास्महे। ततः लृट्लकारे परस्मैपदपक्षे
शेष्यति शेष्यतः शेष्यन्ति शेष्यसि शेष्यतः शेष्यथा शेष्यामि शेष्यावः शेष्यामः आत्मनेपदपक्षे शेष्यते शेष्येते शेष्यन्ते शेष्यसे शेष्येथे शेष्यद्धे शेष्ये शेष्यावहे शेष्यामहे लोटि परस्मैपदपक्षे शिनुतात् शिनोतु शिनुतां शिन्वन्तु शिनु शिनुतात् शिनुतं शिनुत शिनवानि शिनवाव शिनवाम आत्मनेपदपक्षे शिनुतां शिन्वातां शिन्वतां शिनुष्व शिन्वातां शिनुध्वं शिनवै शिनवावहै शिनवामहै लङि परस्मैपदे अशिनोत् अशिनुताम् अशिन्वन् अशिनोः अशिनुतम् अशिनुत अशिनवम् अशिन्व अशिनुव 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 अशिन्व अशिनुम अशिन्म लङि आत्मनेपदपक्षे अशिनुता अशिन्वाताम् अशिन्वत अशिनुथाः अशिन्वाथाम् अशिनुध्वम् अशिन्वि अशिनुवहि अशिन्वहि अशिनुमहि अशिन्महि सम्यक् विधिनिङि परस्मैपदे शिनुयात् शिनुयातां शिनुयुः शिनुयाः शिनुयातं शिनुयात शिनुयां शिनुयाव शिनुयाम आत्मनेपदपक्षे शिन्वीत् शिन्वीयातां शिन्वीरन् शिन्वीथाः शिन्वीयाथां शिन्वीध्वं शिन्वीय शिन्वीवहि शिन्वीमहि सम्यक् आशीलिङि परस्मैपदपक्षे शीयात् शीयास्तां शीयासुः शीयाः शीयास्तं शीयास्त शीयास्म शीयास्व शीयास्म क्षन्तव्य शीयासं शीयास्व शीयास्म आत्मनेपदपक्षे शेषीष्ट शेषीयास्तां शेषीरन् शेषीष्ठाः शेषीयास्थां शेषीध्वं शेषीय शेषीवहि शेषीमहि लुङि परस्मैपदपक्षे अशैषीत् अशैष्टाम् अशैषुः अशैषीः अशैष्टम् अशैष्ट अशैषम् अशैष्व अशैष्म लुङि आत्मनेपदपक्षे अशेष्ट अशेषाताम् अशेषत अशेष्ठाः अशेषाथाम् अशेष्ठम् अशेषि अशेष्वहि अशेष्महि ततः लृङि परस्मैपदपक्षे अशेष्यत् अशेष्यताम् अशेष्यन् अशेष्यः अशेष्यतम् अशेष्यत अशेष्यम् अशेष्याव अशेष्याम लृङि आत्मनेपदपक्षे अशेष्यत अशेष्येताम् अशेष्यन्त अशेष्यथाः अशेष्येथाम् अशेष्यध्वम् अशेष्ये अशेष्यावहि अशेष्यामहि इति इमानि रूपाणि भवन्ति समीचीनम् अग्रिमः धातुः अधुना द्रष्टव्यः व्याख्याता किं कथयति मूले च किमुच्यते पश्यामः डुमिय प्रक्षेपणे इति प्रक्षेपणार्थः अयं धातुः भवति कः डुमिय इति सकर्मकः अयं भवति मूले व्याख्यायां मिनोति इति एकं रूपं दत्तम् एवं खलु अतः मिनोति मिनुतः मिन्वन्ति मिनोषि मिनुतः मिनुतः मिनोमि मिनुवः मिन्वः मिनुमः मिन्मः इति इमानि रूपाणि भवन्ति कथयति उपदेशे एजन्तत्वात् आत्वे अप्राप्ते आह मिनोति मीनाति मिनोतीत्यात्वमिति एजन्तत्वादात्मं नाम आदे च उपदेशे शिति इति भावः अतः मीनाति मिनोति इति सूत्रं पूर्वं पठितमस्ति खलु मीनाति
मीनाति मिनोति दीङान् ल्यपि च इति खलु उच्यते। कथयति एज् विषये अशितीति शेषः इति आत्वं भवति। कथयति आत्वे कृते अणलः औत्वमिति भावः, केन आत् औणलः एवं खलु। लिटः लिटि विशेषः अयं पूर्वं यः पठितः सः उच्यमानः अस्ति तावदेव। कथयति अतुसादौ एज् विषयत्वाभावात् न आत्वम् एरनेकाच इति हण्। अतः मिम्यतुः मिम्युः एवं खलु। तर्हि लिटि प्रथमपुरुषस्य प्रथमपुरुषे कथं रूपाणि, परन्तु अस्माभिः लटि आत्मनेपदपक्षे रूपाणि नोक्तानि खलु। अस्तु, तानि आदौ वदामः। मिनुते मिन्वाते मिन्वते मिनुषे मिन्वाथे मिनुध्वे मिन्वे मिनुवहे मिन्वहे मिनुमहे मिन्महे इति इमानि रूपाणि भवन्ति। लिटि परस्मैपदे तदेव आत्वे सति ममौ इति भवति। आत्वात् अनन्तरम् आत् औणलः इति भवति इति भावः। ममौ मिम्यतुः मिम्युः। व्याख्याता कथयति भारद्वाजनियमात् थलिवेडिति मत्वा आह ममिथ ममाथ। मूले ममिथ ममाथ, द्विवचने मिम्यथुः, बहुवचने मिम्य, उत्तमपुरुषे ममौ मिम्मिव मिम्मिम। सम्यक्। व्याख्याता कथयति थलः पित्वेन अकित्वाद् एज् विषयत्वम्। इटपक्षे आतो धातोः इति भावः। मिम्यथुः मिम्य, ममौ मिम्मिव मिम्मिम। अस्तु, तानि रूपाणि अस्माभिः उक्तानि एव। लिटस्तञ्ज्ञाः मिम्ये क्व अस्ति, मूले अस्ति, मिम्य इति अस्ति। वस्तुतः मिम्ये इति कर्तव्यं वा न वा। तत्र एकारः लुप्तः दृश्यते मूले। मम पुस्तके, भवतां पुस्तके यदि सम्यक् अस्ति तर्हि तु क्लेशो नास्ति। आम्, व्याख्याता कथयति एषः कित्वात् एज् विषयत्वाभावाच्च नात्वमिति भावः। आत्मन् न भवति इति भावः। प्रथमपुरुषस्य अन्यद्रूपद्वयमपि कथयति। मिम्याते मिम्मिरे, अग्रे च कथयति मिम्मिषे मिम्याथे मिम्मिध्वे इति मध्यमपुरुषे, मिम्ये मिम्मिवहे मिम्मिमहे इति च उत्तमपुरुषे रूपाणि कथयति। मूले माता इत्यस्ति। सम्यक्। कथयति मातेति एज् विषयत्वात् अशित्वाच्च आत्वमिति भावः। अस्तु, तर्हि माता मातारौ मातारः मातासि मातास्तः मातास्थ मातास्मि माता स्वः माता स्मः इति परस्मैपदपक्षे। आत्मनेपदपक्षे माता मातारौ मातारः मातासे मातासाथे माताध्वे माता हे माता स्वहे माता स्महे। सम्यक् इति विशेषः। मास्यति मास्यते इति कथयति व्याख्याता। सार्वधातुकेषु शुञ्वत् इति भावः। अस्तु, लृटि आदौ वदामः परस्मैपदपक्षे। मास्यति मास्यतः मास्यन्ति मास्यसि मास्यतः मास्यतः मास्यामि मास्यावः मास्यामः। लटि नैव, अत्रैव लृटि आत्मनेपदपक्षे मास्यते मास्येते मास्यन्ते मास्यसे मास्येथे मास्यध्वे मास्य मास्यावहे मास्यामहे। लोटि परस्मैपदे व्याख्यातरगमे उच्यते वा नैव। अस्तु, तावदेव उक्तं। किं सार्वधातुकेषु पुष्पवत् क्षन्तव्यः शुञ्वत् इति। तर्हि लोटि परस्मैपदे मिनुतात् मिनोतु क्षन्तव्यः मिनोतु मिनुतात् मिनुतां मिन्वन्तु मिनु मिनुतात् मिनुतं मिनुत मिनु मिनवानि मिनवाव मिनवाम। आत्मनेपदपक्षे मिनुतां मिन्वातां मिन्वतां मिनुष्व मिन्वाधां मिनुध्वं मिनवै मिनवावहि मिनवामहि। तत्र लङि परस्मैपदपक्षे अमिनोत् अमिनुताम् अमिन्वन् अमिनोः अमिनुतम् अमिनुता अमिनवम् आमिनुव अमिन्व अमिनुम अमिन्म। ततः
अग्रे लङि आत्मनेपदे अमिनुत अमिन्वाताम् अमिन्वत अमिनुथाः अमिन्वाधाम् अमिनुध्वम् अमिन्वि अमिनुवहि अमिन्वहि अमिनुमहि अमिन्महि। सम्यक्। विधिलिङि परस्मैपदे तावत् रूपाणि भवन्ति। मिनुयात् मिनुयातां मिनुयुः मिनुयाः मिनुयातं मिनुयात मिनुयां मिनुयाव मिनुयाम। आत्मनेपदपक्षे मिन्वीत मिन्वीयातां मिन्वीरन् मिन्वीथाः मिन्वीयाथां मिन्वीध्वं मिन्वीय मिन्वीमहि मिन्वीमहि। आशीलिङि परस्मैपदपक्षे कथयति व्याख्याता मीयात्। मूले रूपं दत्तमस्ति खलु एकं मीयात्। कथयति आशीलिङ्गे परस्मैपदे आशीलिङ्गे परस्मैपदे यासुटः कित्वात् एजविषयत्वाभावाद् आत्वे अकृसार्वधातुकयोर्दीर्घः इति दीर्घः इति भावः। अतः कथं रूपाणि मीयात् मीयास्तां मीयासुः मीयाः मीयास्तन् मीयास्त मीयासं मीयास्व मीयास्म। आत्मनेपदपक्षे कथयति व्याख्याता आशीलिङि तङि इह तङि तङि आह मासीष्ट इति कथयति एजविषयत्वात् आत्वमिति भावः। मासीष्ट मासीयास्तां मासीरन् मासीष्ठाः मासीयास्थां मासीध्वं मासीय मासीवहि मासीमहि। सम्यक्। ततः लुङि परस्मैपदे कथयति व्याख्याता लुङि परस्मैपदे सिचि आत्वे यमरमनुमातां सक्चेति सकिटौ मत्वाः अमासीत्। कथयति सखि सिचः इति सिजलोपः। अस्तु तर्हि परस्मैपदे अमासीत् अमासिष्टाम् अमासिषुः अमासीः अमासिष्टम् अमासिष्ट अमासिषम् अमासिष्व अमासिष्म। आत्मनेपदपक्षे अमास्त कथयति लुङि तङि सिचि आत्वमिति भावः। अमासाताम् अमासत इत्यादि। मध्यमपुरुषे अमास्थाः अमासाधाम् अमाध्वम् अमासि अमास्वहि अमास्महि। सम्यक्। लृङि परस्मैपदे अमास्यत अमास्यताम् अमास्यन् अमास्यः अमास्यतम् अमास्यत अमास्यम् अमास्याव अमास्याम। आत्मनेपदे अमास्यत अमास्येताम् अमास्यन्त अमास्यथाः अमास्येथाम् अमास्यध्वम् अमास्ये अमास्यावहि अमास्यामहि इति इमानि रूपाणि तत्र भवन्ति। सम्यक्। ततः अग्रे कथयति चियचयने इति मूले अस्ति चियचयने प्राणिं चिनोति। तत्र णत्वविशेषः उच्यमानः अस्ति। कथयति चयनं रचना इति अर्थं कथयति। अनिट् सार्वधातुके शून्यवद्रूपाणि प्रणिचिनोति कथयति नेरकदनदिति णत्वमिति भावः। सम्यक्। लिटि अग्रे कश्चन विशेषः वक्ष्यते ततः पूर्वं लटः रूपाणि तु अत्र वयं कथयामः। समीचीनम्। तत्र चिनोति चिनुतः चिन्वन्ति चिनोषि चिनुतः चिनुथ चिनोमि चिनुवः चिन्वः चिनुमः चिन्मः। आत्मनेपदपक्षे चिनुते चिन्वाते चिन्वते चिनुषे चिन्वाते चिनुध्वे चिन्वे चिनुवहे चिन्वहे चिनुमहे चिन्महे इति इमानि रूपाणि भवन्ति। लिटि अधुना कश्चन विषयः उच्यमानः वर्तते। तदर्थं सूत्रम् अग्रिमम् अस्माभिः पठनीयम् अस्ति। विभाषाचेः इति। सम्यक्। विभाषा इति प्रथमान्तं पदं भवति। चेः इति
षष्ठ्यन्तं षष्ठीविभक्तेः एकवचनान्तं पदं भवति। सम्यक्। तत्र चजोः कुघिण्यतोः व्याख्याता किमपि कथयति वा? चजोः कुघिण्यतोः इत्यतः कुग्रहणमनुवर्तते। अभ्यासाच्च इत्यतः अभ्यासादिति। सन्निटोर्जेः इत्यतः सन्निटोः इति च तदा अभ्यासादित्यादिना सूत्रार्थः द्रष्टव्यः। अभ्यासात् परस्य चियः कुत्वं वा स्यात् सनिडिति च। प्रणिचिकाय प्रणिचिचाय अभ्यासः कः चि ततः परतः यः चकारः तस्य कुत्वं विकल्पेन इति भावः। कुत्वपक्षे चिकाय कुत्वा भावपक्षे चिचाय इति एवं रूपाणि। एवमेव आत्मनेपदपक्षे अपि चिक्ये चिच्ये इति रूपद्वयम् उक्तमस्ति। एवं खलु? तर्हि लिटि विकल्पसहितानि नाम आदौ तत्र कुत्वपक्षीयाणि रूपाणि वदामः। चिचाय चिच्यतुः चिच्युः चिच्ये चिचयिथ चिचेथ चिच्यथुः चिच्या चिचाय चिचय चिच्यव चिच्यिम कुत्वपक्षे चिकाय चिक्यतुः चिक्युः चिकयिथ चिकेथ चिक्यथुः चिक्या चिकाय चिकय चिक्यव चिक्यिम। एवं खलु? आत्मनेपदपक्षे कुत्वा भावपक्षे आदौ वदामः। चिच्ये चिच्यात् चिच्चिरे चिच्छीषे चिच्याथ चिच्चिद्वे चिच्ये चिच्चिवहे चिच्चिमहे। कुत्वपक्षे चिक्ये चिक्यात् चिक्किरे चिक्कीषे चिक्याथ चिक्किद्वे चिक्ये चिक्किवहे चिक्किमहे चिक्किवहे चिक्किमहे इति इमानि रूपाणि भवन्ति। मूले ततः अचैषीत् अचेष्टति लुङः रूपद्वयम् उक्तमस्ति। वयं क्रमशः वदन्तः अग्रे गच्छामः। सम्यक्। तत्र लुटि परस्मैपदे चेता चेतारौ चेतारः चेतासि चेतास्थः चेतास्थः चेतास्मि चेतास्वः चेतास्मः। एवं खलु? ततः लुटि आत्मनेपदपक्षे चेता चेतारौ चेतारः चेतासे चेतासाथे चेताध्वे चेताहे चेतास्वहे चेतास्महे। लृटि परस्मैपदे चेष्यति चेष्यतः चेष्यन्ति चेष्यसि चेष्यथः चेष्यतः चेष्यामि चेष्यावः चेष्यामः। आत्मनेपदपक्षे चेष्यते चेष्येते चेष्यन्ते चेष्यसे चेष्यथे चेष्यद्वे चेष्ये चेष्यावहे चेष्यामहे। लोटि परस्मैपदे चिनोतु चिनुतात् चिनुतां चिन्वन्तु चिनो चिनु चिनुतात् चिनुतं चिनुत चिनवानि चिन्वाव चिन्वाम। सम्यक्। आत्मनेपदपक्षे चिनुतां चिन्वातां चिन्वतां चिनुष्व चिन्वातां चिनुद्धं चिनवै चिनवावहि चिनवामहि। परस्मैपदपक्षे अनैव लङि परस्मैपदपक्षे अचिनोत् अचिनोताम् अचिन्वन् अचिनोः अचिनुतम् अचिनुत अचिनवम् अचिनुव अचिन्व अचिनुम अचिन्म। आत्मनेपदपक्षे अचिनुता अचिन्वाताम् अचिन्वता अचिनुथाः अचिन्वाताम् अचिनुद्धम् अचिन्वि अचिनुवहि अचिन्वहि अचिनुमहि अचिन्महि। विधिलिङ्गि परस्मैपदपक्षे चिनुयात् चिनुयातां चिनुयुः चिनुयाः चिनुयातं चिनुयात चिनुयातं चिनुयाव चिनुयाम। आत्मनेपदपक्षे चिन्वीत चिन्वीयातां चिन्वीरन् चिन्वीथाः चिन्वीयातां चिन्वीध्वं चिन्वीय चिन्वीवहि चिन्वीमहि। ततः आशीलिङ्गि परस्मैपदपक्षे चीयात् चीयास्तां चीयासुः चीयाः चीयास्तं चीयास्त चीयासं चीयास्व चीयास्म। आत्मनेपदपक्षे चेशीष्ट चेशीयास्तां चेशीरन् चेशीष्ठाः चेशीयास्तां चेशीध्वं चेशीय चेशीवहि चेशीमहि। लुङि परस्मैपदपक्षे अचैषीत् अचैष्टाम् अचैषुः अचैषीः अचैष्टम् अचैष्ट अचैषम् अचैष्व अचैष्म। आत्मनेपदपक्षे अचेष्ट अचेषाताम् अचेषत अचेष्टाः अचेषाथाम्
अचेष्ढुम् अचेषि अचेष्वहि अचेष्महि लृङि परस्मैपदपक्षे अचेष्यत् अचेष्यताम् अचेष्यन् अचेष्यः अचेष्यतम् अचेष्यत अचेष्यम् अचेष्याव अचेष्याम आत्मनेपदपक्षे अचेष्यत अचेष्येताम् अचेष्यन्त अचेष्यतः अचेष्येथाम् अचेष्यध्वम् अचेष्ये अचेष्यावहि अचेष्यामहि इति इमानि रूपाणि तत्र भवन्ति। अधुना अग्रिमं धातुम् अग्रिमे पाठे पठिष्यामः। एतं पाठम् अत्रैव उपसंहरामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं दोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते स्वादिप्रकरणस्यास्य प्रथमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।